नमो गिरिशयाय च शिपिविशाय च नमो मेघश्रवाय च कुमते च नमो रसाय च वामनाय च नमो बृहते च परिधीयसे च नमो हृदाय च सपृधे च नमो ज्ञाय च प्रथमाय च नमः आसवे चाजिराय च नमः शीघ्राय च सेव्याय च नमः पूर्ण्याय च वसन्याय च नमो नारेयाय च देव्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगलभाय च नमो जगन्याय च बुधन्याय च नमः सौम्याय च प्रतिसर्गाय च नमो जाम्याय च चेन्याय च नमः सौम्याय च वसन्याय च नमः पूर्ण्याय च भल्याय च नमो वन्याय च कक्षाय च नमः सर्वाय च प्रतिसर्वाय च नमः आसुकेनाय च सुरताय च नमः शूराय च भवेदिने च नमो बिल्वने च कवचने च नमो वर्मणे च वरुदिने च नमः श्रुताय च श्रुतसैन्याय च नमो तद्भव्याय च हनन्याय च नमो ऋषभे च प्रमिसाय च नमो निगङ्गिणे च कुदिमते च नमः तीक्ष्णे खवे चायुधने च नमः सायुधाय च सुधन्वने च नमः श्रोत्याय च वाक्याय च नमः काट्याय च निरस्याय च नमो नादेयाय च वैसन्ताय च नमः भूम्याय च वाक्याय च नमो प्रेत्याय च विरुद्धाय च नमो वर्ग्याय च वाक्याय च नमो वाक्याय च रेभ्याय च नमो वास्तुवाय च वास्तुवाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः संगमे च वसुपतये च नमः उग्राय च भीमाय च नमो ग्रीवदाय च दूरेवदाय च नमो अत्रे च हनीयसे च नमो ऋषेभ्यो हरिगे